नमो भगवते वासुदेवाय। श्रीशुक उवाच ते नागराजमामन्त्र्यफलभागेन वासुकिं परिवीय गिरौ तस्मिन्नेत्रमब्धिं मुदान्विताः आरेभिरे सुसंयत्ता अमृतार्थं कुरुद्वः हरिः पुरस्ताज्जगृहे पूर्वं देवास्ततो भवन् तन्नैच्छन्दैत्यपतयो महापुरुषचेष्टितं न गृह्णीमो वयं पुच्छमहेरङ्गममङ्गलम् स्वाध्यायश्रुतसम्पन्नाः प्रख्याता जन्मकर्मभिः इति तूष्णीं स्थितान् दैत्यान् विलोक्य पुरुषोत्तमः स्मयमानो विसृज्याग्रं पुच्छं जग्राह सामरः कृतस्थानविभागास्त एवं कश्यपनन्दनाः ममन्थुः परमायत्ता अमृतार्थं पयोनिधिं मथ्यमानेर्नवेशोद्रिरनाधारो ह्यपोविशत् ध्रियमाणोऽपि बलिभिर्गौरवात् पाण्डुनन्दना ते सुनिर्विण्णमनसः परिम्लानमुखश्रियः आसन् स्वपौरुषे नष्टे दैवेनातिबलीयसा विलोक्य विघ्नेशविधिं तदेश्वरो दुरन्तवीर्यो वितथाभिसन्धिः कृत्वा वपुः काच्छपमद्भुतं महत्प्रविश्यतोऽयं गिरिमुज्जहार तमुत्थितं वीक्ष्य कुलाचलं पुनः समुत्थिता निर्मथितुं सुरासुराः दधार पृष्ठेन सलक्षयोजनप्रस्तारिणा द्वीप इवापरो महान् सुरासुरेन्द्रैर्भुजवीर्यवेपितं परिभ्रमन्तं गिरिमङ्गपृष्ठतः बिभ्रत्तदावर्तनमादिकच्छपो मेनेऽङ्गकण्डूयनमप्रमेयः तथा सुरानाविशदासुरेण रूपेण तेषां बलवीर्यमीरयन् उद्दीपयन् देवगणांश्च विष्णुर्दैवेन नागेन्द्रमबोधरूपः उपर्यगेन्द्रं गिरिराडिवान्य आक्रम्य हस्तेन सहस्रबाहुः तस्थो दिवि ब्रह्म भवेन्द्रमुख्यैरभिष्टुवद्भिः सुमनोभिवृष्टः उपर्यधश्चात्मनि गोत्रनेत्रयोः परेण ते प्राविशता समेधिताः ममन्थुरन्धिन्तरसा मदोत्कटा महाद्रिणा क्षोभितनक्रचक्रम् अहीन्द्रसाहस्रकठोरदृङ्मुखश्वासाग्निधूमाहतवर्चसोऽसुराः पौलोमकालेयबलील्वलादयो दावाग्निदग्धाः सरला इवाभवन् देवांश्च तच्छ्वासशिखाहतप्रभान् धूम्राम्बरस्रग्वरकञ्चुकाननान् समभ्यवर्षन् भगवद्वशाघनाववुः समुद्रोर्म्युपगूढवायवः मथ्यमानात्तथा सिन्धोर्देवासुरवरोधपैः यदा सुधा न जायेत निर्ममन्थाजितस्वयम् मेघश्यामः कनकपरिधिः कर्णविद्योतविद्युन्मूर्ध्निभ्राजद्विलुलितकचस्रग्धरो रक्तनेत्रः जयित्रैर्दोर्भिर्जगदभयदैर्दन्दशोकं गृहीत्वा मथ्नन्मथ्ना प्रतिगिरिरिवाशोभताथोद्धृताद्रिः निर्मथ्यमानादुदधेरभूद्विषं महोल्बणं हालहलाह्वमग्रतः सम्भ्रान्तमीनोन्मकराहि कच्छपात्तिमिद्विपग्राहतिमिङ्गिलाकुलात् तदुग्रवेगं दिशि दिश्युपर्यधो विसर्पदुत्सर्पदसह्यमप्रति भीताः प्रजादुद्रुवुरङ्गसेश्वरा रक्ष्यमाणाः शरणं सदाशिवम् विलोक्य तन्देववरं त्रिलोक्या भवाय देव्याभिमतं मुनीनाम् आसीनमद्रावपवर्गहेतोस्तपोजुषाणं स्तुतिभिः प्रणेमुः प्रजापतय ऊचुः
देवदेव महादेव भूतात्मन् भूतभावना त्राहि नः शरणापन्नां स्त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः तन्त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो धत्से यदा स्वदृग्भूमन् ब्रह्मविष्णुशिवाभिधा त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरः त्वं शब्दयोनिर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्मस्त्वय्यक्षरं यत्त्रिवृदा मनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजम् कालङ्गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णो रसनं जलेशम् नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुंषि जलं स्मरेदः परावरात्माश्रयणं तवात्मा सोमो मनोद्यौर्भगवञ्चिरस्ते कुक्षिः समुद्रागिरयोस्थिसङ्घारो माणि सर्वौषधिवीरुधस्ते छन्दांसि साक्षात् तव सप्तधा तवस्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेशयैस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थितिस्ते छायात्वधर्मोर्मिषु यैर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मनः शास्त्रकृतस्तवेक्षा छन्दोमयो देवऋषिः पुराणः न ते गिरित्राखिललोकपालविरिञ्च वैकुण्ठसुरेन्द्रगम्यम् ज्योतिः परं यत्र रजस्तमश्च सत्त्वन्न जद्ब्रह्म निरस्तभेदम् कामाध्वरत्रिपुरकालगराद्यनेकभूतद्रुहः क्षपयतस्तुतयेन तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्रबन्धिस्फुलिङ्गशिखया भसितन्न वेद ये त्वात्मरामगुरुभिर्हृदि चिन्तिताङ्घ्रिद्वन्द्वं चरन्तमुमया तपसाभितप्तं कथन्त उग्रपरुषं निरतं श्मशाने तेनो नमूतिमविदं स्तवहातलज्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जस्वरूपगमने प्रभवन्ति भूम्नः ब्रह्मादयः किमुत संस्तवने वयन्तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत्परं प्रपश्यामो न परन्ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः। श्रीशुक उवाच तद्वीक्ष्य व्यसनन्तासां कृपया भृशपीडितः सर्वभूतसुहृद्देव इदमाह सतीं प्रियां। शिव उवाच अहो बत भवान्येतत्प्रजानां पश्य वैशसं क्षीरोदमथनोद्भूतात् कालकूटादुपस्थितम् आसां प्राणपरीप्सूनां विधेयमभयं हि मे एतावान् हि प्रभोरर्थो यद्दीनपरिपालनं प्राणैः स्वैः प्राणिनः पान्ति साधवः क्षणभङ्गुरैः बद्धवैरेषु भूतेषु मोहितेष्वात्ममायया पुंसः कृपयतो भद्रे सर्वात्मा प्रीयते हरिः प्रीते हरौ भगवति प्रीयेऽहं सचराचरः तस्मादिदङ्गरं भुञ्जे प्रजानां स्वस्तिरस्तु मे। श्रीशुक उवाच एवमामन्त्य भगवान् भवानीं विश्वभावनः तद्विषं जग्धुमारेभे प्रभावज्ञान्वमोदत ततः करतलीकृत्य व्यापि हालाहलं विषम्
अभक्षयन्महादेवः कृपया भूतभावनः तस्यापि दर्शयामास स्ववीर्यञ्जलकल्मषः यच्चकारगले नीलं तच्च साधोर्विभूषणम् तप्यन्ते लोकतापेन साधवप्रायशो जनाः परमाराधनं तद्धि पुरुषस्याखिलात्मनः निशम्य कर्म तच्छम्भोर्देवदेवस्य मेढुषः प्रजादाक्षायणी ब्रह्मा वैकुण्ठश्च शशंसिरे प्रस्कन्नं पिबतः पाणेर्यत्किञ्चिज्जगृहुस्म तत् वृश्चिका हि विशौषध्योदन्तशोकाश्च ये परे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मृतमथने सप्तमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।